अस्मद्गुरुभ्यो नमः। लक्ष्मीनाथसमारम्भां नाथयामनमध्यमम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परां। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। श्रीवेदान्तदेशिकनुगृहीत यथोक्तकार्यस्तोत्रं वेगासेतुस्तोत्रं श्रीमान् वेङ्कटनाथार्य कवितार्केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमन् वेङ्कटनाथार्य कवितार्केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। एकं वेगवती मध्ये अस्ति शैले च दृश्यते उपायफलभावेन स्वयं व्यक्तं परं महम् ईष्टे गमयतं सारम् एष सेतुर्भङ्गुरः यत्र सारस्वतं स्तोत्रविश्राम्यते विशृङ्खलम्। जयतु जगदेकसेतुः वेगवती मध्यलक्ष्मितो देवः प्रशमयति यः प्रजानं प्रथितानं संसारजलधि कल्लोलान्। भातु मे चेतति विष्णुसेतुः वेगपागागवेगो विघातहेतुः। अम्भोजयनेर्यतु भग्नमासीत् अभङ्गरक्ष अयमेधदीक्ष। चतुराननसप्ततं तु भोक्ता सरितं वेगवतीमसौ निरन्दन्। परिशिष्यति मङ्गलानि पुंसां भगवान् भक्तिमतां यथोक्तकारी। श्रीमान् पितामहः वधूपरिचर्यमाणाः सेतभुजङ्गसेनसमहाभुजङ्गः प्रत्यादिशंसति भवसं च सञ्चरणां प्रजानं भक्तानुघ्नन्तुरिह यस्य गतागतानि। प्रसहितमे अयमेधव्याप्य परं पद्मयोनेः श्रुतजनपरतन्त्रं शेषभोगे सेनाम्। शरणमुपगस्य स्माः शान्तनिशेषदोषं शतमणिमेकमणिं सेतुं शाश्वतं वेगावच्च। शरणमुपगतालं सोऽयमादेशकारिः समतु परितापं समुखस्वरजन्तोः सर्वजन्तोः शतगुणपरिणामसन्निधौ यस्य नित्यं वरवितरणभौमो वारुणाद्रीश्वरस्य। काञ्चीभाग्यं कमलनिलया चेतसो अष्टभिः अभीष्टसिद्धिः कल्याणवाहनिधिरविकलः कोऽपि कारुण्यराशिः। पुण्यानं नः पर्णमतिरसो भूषन् भोगशय्यां वेगासेतु जयतु विपुलो विश्वरक्षैकहेतोः। वेगसेतोरिद्धं स्तोत्रं वेङ्कटेशेन निर्मितं हे पठन्तु जनाः तेषां यथोक्तं हरि। कवितार्कसमवाय कल्याणगुणसारणे श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। स्वस्ति श्रीराम।